सुदेवाय सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्दभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैः अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं चक्रवाडी द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्धतिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रहसिदोल्लासं सुनासापुडं गण्ड्योदन्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभं त्वद्रुवं वनमाल्यकारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्गारि पङ्गेरुकाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवार्तिचिदम् पठन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगतः सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसम् भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे क्राणं ശ്രവണമപി തേ ചാരുചരിതേ. ദശകം 74. ഭഗവാന്റെ മധുരാപുരീരപ്രവേശം. सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिदाशनः सखिजनैः यादपुरीमीक्षितुं प्राभो राजपदं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोद्यद्गणगण्यपुण्यनिगलैः आकृष्यमाणोऽनुकिम् त्वत्पादद्युतिवत्सरागसुभगा त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोदररुजो लोला भवदृष्टिवत् हारिण्यस्त्वद्दुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योलसिता कचौखरुचिवत् राजत्कक्लापाश्रिताः तासामाकलयन्नपाङ्गवलनै मोदं प्रहर्षाद्भुतव्यालोलेषु जनेषु तत्र रजकं कञ्चित् पडीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं यागीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृदा सोऽप्यापपुण्यां गतिम् भूयो वायगमेगमायतमदिं तोषेण वेषोचितं दाश्वासं स्वपदं निनेद सुकृतं को वेद जीवात्मकां मालाभिस्तवगैस्तवैरपि पुनः मालाकृता मानितो भक्तिं तेन वृतां दिदेशितः परां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जबिज्लोचनां पदि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्ग रागमददातस्या महान्तं हृदि चित्तस्तामृजुदामदपदयितुं गात्रयपि सत्स्यास्फुटं गृह्णन् मञ्जुकरेण तामुदनयन भावन् जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपाभाजनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चनगदा मार्गे निबद्धाञ्जलिः नातिष्ठं बदका यदोद्य विपुलामार्तिं व्रजामि प्रभो एषामीति विमुक्तया विभगवन्नालेपदात्र्या तया दूरात् कादरया निरीक्षितगതി त्वं प्राविशो गोपुरम् आघोषानुमिदत्वदागममहाहर्षोल्लदेवकी वक्षोजप्रगलल्पयोरसमिषात् त्वत्कीर्तिरन्तर्गताम् आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषै दूरेण दत्तान्तरकाम् स्रग्भिर्भूषितमर्चितं वरदनुर्मामेधि वादात्पुरकाम् प्रागृह्णा समयोपयः किल समाक्राक्षीरभाङ्क्षीरपि श्वक्कं सक्षपणोत्सवस्य पुरतः प्रारम्भतुर्योपमा चाबध्वं समहाध्वनिस्तव विभो देवानरोमाञ्जयत्
कंसस्यापि च वेपदुस्तदुदितः कोदण्डखण्डद्वयी चाण्डाभ्याहद रक्षिपूरुषरवैः उत्कूलितो भूत्वया शिष्टैः दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्नासकरादिगाविरहजं खेदं वदन् स्वप्रस्वपन् आनन्दन्नवतारकार्यखडनात् पादेश संरक्ष मां श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द